हरि ओं प्रिय छात्राः, पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। प्रिय संस्कृत छात्राः, विद्यागमयोजनायाः संवेदकक्षायां वयं सर्वे उपस्थिताः। DSCRT द्वारा एषा योजना स्वीकृता अस्ति। सर्वे वयं गृहेव उपविश्य अध्ययनं कुर्वन्तः स्मः। अध्ययनप्रक्रिया निरन्तरा अस्ति। वयं सर्वे ससन्तोषं पठामः। पश्यतु, अद्य वयं 10वीं कक्षायाः व्याकरणविचारे किञ्चिदिव परिचयं प्राप्तुं प्रयत्नं कुर्मः। विषयस्तु कृदन्तः इति। सुप्तिङन्तं पदम् इति कथ्यते। सुबन्तञ्च तिङन्तञ्च पदसंज्ञं स्यात्। सुबन्तं नाम किं? नामपदं। कृदन्तः तत्रापि भेदद्वयम् अस्ति। अग्रे पश्यामः पाठ्यांशाः। कृदन्तः, कृदन्तभेदाः, कृदन्तव्ययानि, तत्र कति भेदाः सन्ति, कृदन्तनामपदानि अथवा विशेषणानि, तत्र कति भेदाः भवन्ति, उदाहरणानि कानि। एवम् अद्य एतान् अंशान् वयं पठितुं प्रयत्नं कुर्मः। समीचीनं? पश्यन्तु, कृदन्तः, तर्हि पाठस्य नाम कृदन्तः इति। अत्र वयं कृदन्तस्य स्वरूपं किम् इति ज्ञातुं प्रयत्नं कुर्मः। कृत्प्रत्ययान्ताः शब्दाः कृदन्ताः इति कथ्यन्ते। यदा कृत्प्रत्ययः भवति तस्य कृदन्त इति नाम। समीचीनं? कृत्प्रत्ययाः केभ्यः भवन्ति इति पुनः प्रश्नः। कृत्प्रत्ययाः धातुभ्यः भवन्ति। पश्यन्तु छात्राः, कृत्प्रत्ययाः कुत्र भवन्ति? धातुभ्यः भवन्ति। तर्हि धातुः कृत्प्रत्ययः कृदन्तः इति स्पष्टम् अभवत्। पुनः वदामि, धातुः कृत्प्रत्ययः कृदन्तः इति स्पष्टं जातं। पश्यन्तु, एकम् उदाहरणं पश्यामः। पठ् इति धातुः, त्वा इति प्रत्ययः, पठित्वा इति रूपं। पश्यतु, पठ् इति धातुः, त्वा इति प्रत्ययः, पठित्वा इति कृदन्तपदम्। अस्यैव वयं कृदन्त कृदन्त इति वदामः। अग्रे गच्छामः। तर्हि कृदन्ते कति भेदाः सन्ति महोदय इति चेत् प्रधानतया भेदद्वयम् अस्ति। कृदन्त अव्ययानि, कृदन्त नामपदानि, तस्य पुनः विशेषणानि इत्यपि नाम अस्ति। पश्यन्तु, कृदन्त अव्ययेषु कति भेदाः इति भवन्तः सर्वे नवमी कक्षायां पठितवन्तः। एकवारं पुनस्मारणं। पश्यतु, कृदन्त अव्यये भेदत्रयम् अस्ति। त्वान्ताव्ययं, तुमन्नन्ताव्ययं, ल्यबन्ताव्ययं। कथं तस्य अभिज्ञानम्, ऐडेण्टिफिकेशन् कथं भवति आचार्य इति प्रश्नः क्रियते चेत् एवं समाधानं। यदि त्वा प्रत्ययः भवति त्वान्ताव्ययं, यदि तुमुन् प्रत्ययः भवति तुमुन्नन्ताव्ययं, यदि लप् प्रत्ययः भवति ल्यबन्ताव्ययम्। एवं विवेकः। एवं वयं तस्य स्वरूपं ज्ञातुं प्रयत्नं कुर्मः। पश्यन्तु, एवमेव कृदन्तनामपदे पुनः भेदाः सन्ति वाचार्य? सत्यम्। अत्रापि पुनः वर्तमानकृदन्तः, भूतकृदन्तः, विध्यर्थककृदन्तः इति भेदत्रयम् अस्ति। कथम् अभिज्ञानम्, ऐडेण्टिफिकेशन् कथं? छात्राः, प्रत्ययम् आश्रित्य वयं कः कृदन्तः इति नाम ज्ञातुं शक्नुमः। पश्यन्तु, प्रत्ययौ द्वौ स्तः, शत्रुप्रत्ययः, शानित् प्रत्ययः। एवमेव भूतकृदन्ते अपि पुनः प्रत्ययद्वयम् अस्ति। पश्यन्तु, तवतु प्रत्ययः, क्त प्रत्ययः। एवमेव विध्यर्थककृदन्ते अपि पुनः एवं प्रत्ययौ स्तः। किं नाम? तयोः नाम किं? तव्यत् प्रत्ययः, अनियर् प्रत्ययः। ज्ञातं खलु? आहत्य
कृदन्तः कृदन्त अव्ययं कृदन्त नामपदम् एवं तत्र कति भेदाः सन्ति कथं सिद्ध्यति इति इदानीम् अवलोक्यते। प्रथमं तावत् त्वान्त अव्ययस्य नियमानुसारम् उदाहरणं ज्ञातुं प्रयत्नं कुर्मः। नियमः एवम् अस्ति, द्वयोः क्रिययोः समानकर्तृकत्वे पूर्वतनक्रियावाचकधातोः त्वा प्रत्ययः भवति। कश्चित् कर्ता कार्यद्वयं करोति तदा पूर्वतनक्रिया या अस्ति, पूर्वतनकार्यं यदस्ति तस्य वाचकः धातुः यः अस्ति तस्य त्वा प्रत्ययः भवति। उदाहरणम् अवलोकयामः, स्पष्टं भवति। बालकः पठित्वा शालां गच्छति। आचार्येण गृहकार्यं दत्तमासीत्, कथां लिखतु, व्यक्तिपरिचयं लिखतु इत्यादि नाटकं लिखतु। सः लिखित्वा पठितवान्, तदा अस्य वाक्यस्य प्रयोगः बालकः पठित्वा शालां गच्छति। पठनरूपम् एका क्रिया, शालागमनरूपम् अपरा क्रिया। ज्ञातं खलु? पठित्वा इति त्वान्त अव्ययम्। पश्यतु, उदाहरणं पश्यामः। बालकः दूरदर्शनं दृष्ट्वा सन्तोषम् अनुभवति। किमस्ति? बालकः दूरदर्शनं पश्यति, सन्तोषम् अनुभवति। तदा वाक्यम् एवं करणीयं, बालकः दूरदर्शनं दृष्ट्वा सन्तोषम् अनुभवति। अग्रे पश्यामः, तुमुन्नन्त अव्ययं, तुमुन् प्रत्ययः। उद्देशक्रियावाचकधातोः तुमुन् प्रत्ययः भवति। नाम कश्चित् छात्रः परीक्षां लेखितुं विद्यालयं गच्छति, तर्हि लेखनरूपक्रिया उद्देशः, अतः लेखितुम् इति रूपं भवति। पश्यन्तु, एकम् उदाहरणम् अवलोकयामः। बालकः पठितुं शालां गच्छति। पठितुम् इति तुमुन्नन्त अव्ययं। समीचीनम्। अत्र एका बालिका किं करोति? पश्यतु प्रियछात्राः, बालिका दोलायाम् उपवेष्टुम् इच्छति। वायोः सेवनं कुर्वती, उत्तमवातावरणे, शुद्धवातावरणे सा क्रीडितुम् इच्छति। अतः बालिका दोलायाम् उपवेष्टुम् इच्छति। ल्यबन्ताव्ययं। पश्यन्तु प्रियछात्राः, नियमः एवं वर्तते, यदा धातोः पूर्वम् उपसर्गः भवति तदा त्वा प्रत्ययस्य स्थाने ल्यप् आदेशः भवति। एवं नियमः। नाम धातुः एकः, अग्रे त्वा प्रत्ययस्य उपस्थितिः। यदि पूर्वं, नाम धातोः पूर्वम् उपसर्गाणां संयोजनं कुर्मः तदा ल्यबन्ताव्ययम् इति व्यवहारः। उदाहरणं पश्यामः, ज्ञायते। बालकः कक्ष्यां प्रविश्य पठति। शालां गतवान्, कक्षायाः अन्तः गच्छति, तदा व्यवहारः बालकः कक्ष्यां प्रविश्य पठति। गुरुः कक्ष्यां प्रविश्य पाठयति। समीचीनं। भक्तः देवमन्दिरं प्रविश्य नमति। एवं प्रविश्य, प्रणम्य, विचिन्त्य, अवलोक्य, आगत्य, आदाय, विदाय एवं व्यवहारः। सर्वत्रापि उपसर्गस्य तत्र संयोजनम् अस्ति, नाम उपसर्गः श्रूयते। अत्र प्रविश्य इति ल्यबन्त अव्ययं। पश्यतु, पक्षी पत्राणि स्वीकृत्य उड्डयति। उड्डयनं करोति। किम् उड्डयनं करोति? हारुत्तदे। पक्षी गगने उड्डयनं करोति। सम्यक् अस्ति खलु? पक्षी पत्राणि स्वीकृत्य उड्डयति। स्वीकाररूप एका क्रिया, एवमेव उड्डयनम् अन्या क्रिया। अतः एवमेव अग्रे पश्यामः, कृदन्त नामपदानि। द्वितीयः प्रभेदः कृदन्त नामपदानि। समीचीनम्। अत्र वर्तमानकृदन्तः, भूतकृदन्तः, विध्यर्थककृदन्तः इति भेदत्रयम् अस्ति इति उक्तमासीत्। इदानीं प्रथमः भेदः वर्तमानकृदन्तः। पश्यन्तु, अत्रापि प्रत्ययद्वयं श्रूयते, शत्रुप्रत्ययः, शानच् प्रत्ययः। प्रियछात्राः, 500 अधिकाः
कृत्प्रत्ययाः सन्ति, किन्तु सौकर्यं भवतु, पठनार्थं सौलभ्यं भवतु इति केवलं 6 प्रत्ययाः अत्र प्रदत्ताः। वयम् आनन्देन पठितुं शक्नुमः खलु, कोऽपि क्लेशः नास्ति, सहजतया पठामः। अत्र शत्रुप्रत्ययः शानच् प्रत्ययः एवं प्रत्ययद्वयम् अस्ति। प्रथमं शत्रुप्रत्ययस्य नियमं पश्यामः। वर्तमानकालार्थे परस्मैपदिनः धातोः शत्रुप्रत्ययः भवति। प्रियछात्राः, धातौ भेदत्रयं श्रूयते। परस्मैपदिनः, आत्मनेपदिनः, केचन उभयपदिनः इति। यदा परस्मैपदिनः धातवः भवन्ति तदा शत्रुप्रत्ययस्य व्यवहारः। यदि आत्मनेपदिनः भवन्ति तत्र शत्रुप्रत्ययस्य प्रसक्तिः नास्ति। एवं विवेकः। वर्तमानकालार्थे परस्मैपदिनः धातोः शत्रुप्रत्ययः भवति। वर्तमानकालं बोधयति। यदि वर्तमानकृदन्तः वर्तमानकालं बोधयति। उदाहरणं पश्यामः। बालकः गच्छन् पठति। कदाचित् परीक्षासमये वयं बहिः पश्यामः, शालागमनसन्दर्भे वाहने उपविश्य अपि छात्राः पठन्ति। नाम सहजतया सम्यक् अङ्काः प्राप्तव्याः इति धिया पुनः पुनः पठ्यते चेत् प्रयत्नस्तु श्लाघ्यः खलु। बालकः गच्छन् पठति। गच्छन् अत्र शत्रुप्रत्ययः अस्ति, वर्तमानकृदन्तः। एवमेव लिङ्गभेदः अस्ति वा कृदन्ते? सत्यं, कृदन्त अव्यये लिङ्गभेदः नास्ति। बालिका लिखति। बालिका किं करोति? बालिका लिखति। बालिका पठन्ती लिखति। पश्यतु, बालिका किं करोति? पठन्ती लिखति। नाम क्रियाद्वयम् अस्ति। पठन्ती इति स्त्रीलिङ्गरूपं, पठन् पुल्लिङ्गरूपं, पठन्ती स्त्रीलिङ्गरूपं, शत्रुप्रत्ययः वर्तमानकृदन्तः। अत्र पश्यतु, शुनकः कथं दूरदर्शनं पश्यति? न केवलं दर्शनं, किं करोति? उपरि उपरि गच्छति। शुनकः दूरदर्शनं पश्यन् क्रीडति। पश्यन् वर्तमानकृदन्तः। दृशिर्धातुः शत्रुप्रत्ययः, पश्यन् इति रूपं वर्तमानकृदन्तः। अवगतं खलु? ज्ञातं वा? शुनकः किं करोति? दूरदर्शनं पश्यन्नेव क्रीडति। अग्रे गच्छामः। पश्यतु, अत्र सुन्दरमस्ति खलु। चटकः फलं खादन् अस्ति। चटकः किं करोति? सावधानेन पश्यतु। चटकः फलं खादन् अस्ति, वर्तमानकृदन्तः। खादति इति क्रियापदं, खादिति धातुः शत्रुप्रत्ययस्य प्रयोगे किं भवति? खादन् इति रूपं। चटकः इति पुल्लिङ्गे अस्ति। समीचीनं। यदि स्त्रीलिङ्गे भवति तदा रमा खादन्ती अस्ति इति व्यवहारः। अग्रे गच्छामः। प्रियछात्राः, द्वितीयः प्रत्ययः शानच् प्रत्ययः। कः प्रत्ययः? शानच् प्रत्ययः। कालस्तु वर्तमानकालः, आत्मनेपदिनः धातोः शानच् प्रत्ययः भवति। कः धातुः आत्मनेपदी भवति इति चेत् वृतुवर्तने लभ् धातुः, एवं शुभ धातुः शोभते इति भवति, विराजते। एतानि सर्वाणि आत्मनेपदविशिष्टक्रियापदानि। उदाहरणं पश्यामः। देवं वन्दमाना बालिका गायति। भज गोविन्दम् अथवा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी, एवं रूपेण देवस्य स्तुतिं करोति एषा बालिका। देवं वन्दमाना बालिका गायति। अत्र क्रियाद्वयम् अस्ति, वन्दनरूपक्रिया एवं गानरूपक्रिया। अतः अत्र वन्द इति धातोः शानच् प्रत्ययः मुक् इति आगमः भवति। मकारः तत्र श्रूयते। वन्दमाना इति रूपसिद्धिः। ज्ञातं खलु? अन्यत् उदाहरणं पश्यन्तु। एधमानं सस्यं पश्य। चित्रस्य अवलोकनेन ज्ञायते लघुसस्यम् आसीत्, तत् किं भवति? वर्धमानं भवति, वर्धते।
अत्रापि आत्मनेपदविशिष्टक्रियापदम् अतः अस्य धातोः शानच् प्रत्ययः वर्तमानकृदन्तः। एवं लभमानः, वर्तमानः, वन्दमानः, शोभमानः, विराजमानः एतानि सर्वाणि लिङ्गत्रये अपि उपयोक्तुं शक्नुमः। समीचीनं। वन्दमानः, वन्दमाना, वन्दमानम् एवं लिङ्गत्रयेपि व्यवहारः। पश्यन्तु, भूतकृदन्तः, द्वितीयकृदन्तः भूतकृदन्तः। अत्रापि प्रत्ययद्वयं त प्रत्ययः, तवतु प्रत्ययः। यदा क्त प्रत्ययस्य संयोजनं भवति तदा भूतकृदन्तः इति व्यवहारः। तर्हि अस्य नियमः कः आचार्य? पश्यन्तु, भूतकालार्थे सकर्मकधातोः कर्मणि अकर्मकधातोः कर्तरिभावे च भवति। यदा क्रियापदस्य पाठः भवति तदा भवन्तः ज्ञातवन्तः सकर्मकधातुः अकर्मकधातुः द्विकर्मकधातुः इति 2000 धातवः सन्ति। तत्र भेदत्रयं श्रूयते, सकर्मकः, अकर्मकः, द्विकर्मकः। एवं गत्यर्थकधातोः कर्तरि कर्मणि च भवति। एवं नियमः। बालकेन पाठः पठितः, तेन पश्यन्तु धावितं, सेवकः ग्रामं गतः, सेवकेन ग्रामः गतः। एवं उदाहरणानि अत्र पठितः, धावितं, गतः, पुनः गतः नाम गत्यर्थकधातुः यदा भवति ग्रामं गतः इत्यपि शुद्धं वाक्यं, ग्रामः गतः इत्यपि शुद्धं वाक्यं। बालकेन पाठः पठितः, बालकेन तृतीया विभक्तौ अस्ति, पाठः इति प्रथमा विभक्तौ अस्ति, पठितः। अन्यदपि अत्र चिन्तयितुं शक्नुवन्ति भवन्तः, कर्मणि प्रयोगे भवति। क्त प्रत्ययान्तं पदं सर्वदा कर्मणि प्रयोगे श्रूयते। एवमेव क्तवतु प्रत्ययान्तं पदं सर्वदा कर्तरि प्रयोगे एव भवति इति स्पष्टं ज्ञातव्यं। तेन धावितं, धाविति धातुः अकर्मकः, अतः भावे प्रयोगः। यदि अकर्मकधातुः कर्तरि अपि भवति, भावे अपि भवति। जानन्ति सर्वे खलु? अग्रे गच्छामः। पश्यतु, एषा किं करोति? महिलया फलं खादितं। यदा खादनरूपक्रिया समाप्यते तदा व्यवहारः महिलया फलं खादितं। खादितम् इति अन्यवर्णेन दत्तमस्ति, सावधानेन पश्यन्तु छात्राः। खादितं पश्यतु, क्त प्रत्ययान्तः कृदन्तः भूतकृदन्तः। तर्हि वयं कथं तत्र उत्तरं लिखामः इति चेत्, महिलया फलं खादितम् इति वाक्यम् अस्ति, खादितम् इति पृथक् विलिख्य क्त प्रत्ययः भूतकृदन्तः इति लिखामः। समीचीनम्। एवमेव मया फलं खादितं, तेन पाठः पठितः, छात्रैः शाला गता, छात्रैः प्रवासः कृतः। एवं भूतकृदन्ते विविधाः प्रयोगाः करणीयाः। प्रियछात्राः, भूतकृदन्तः द्वितीयप्रत्ययः तवतु प्रत्ययः। कथम् अभिज्ञानम्, ऐडेण्टिफिकेशन् कथम् आचार्य? वान् इति भवति। दत्तवान्, कृतवान्, पठितवान्, उक्तवान् अथवा पठितवती, उक्तवती, दत्तवती एवं भवति। नियमः एवम् अस्ति छात्राः, भूतकालार्थे सर्वेभ्यः धातुभ्यः कर्तरि प्रयोगे तवतु प्रत्ययः भवति। अंशद्वयम् अस्ति, पश्यतु। कालः कः? भूतकालः। प्रयोगः कः? कर्तरि प्रयोगः। एवं अंशद्वयम् अत्र वर्तते। भूतकालार्थे सर्वेभ्यः धातुभ्यः कर्तरि प्रयोगे तवतु प्रत्ययः भवति। बालकः पाठं पठितवान्। मया पूर्वम् उक्तं, वान् अथवा वती, वत् इति यदि श्रूयते भूतकृदन्तः इति व्यवहारः। क्त प्रत्ययः तवतु प्रत्ययः। अत्र तवतु प्रत्ययस्य श्रवणं भूतकृदन्तः इति लिख्यते। बालकः पाठं पठितवान्। बालकः प्रथमा विभक्तौ, पाठं कस्यां विभक्तौ अस्ति कथयतु? समीचीनं, पाठं द्वितीया विभक्तौ अस्ति, पठितवान् भूतकृदन्तः। बालिका किं भवति तर्हि स्त्रीलिङ्गे? पश्यामः,
पठितवती। पश्यतु, पठितवान् पठितवती, गतवान् गतवती, उक्तवान् उक्तवती, श्रुतवान् श्रुतवती, माता क्षीरं दत्तवती, पिता धनं दत्तवान्, किमपि मधुरं स्वीकरोति इति पुत्राय धनं दत्तवान्, प्रेषितवान्, पिता पत्रं प्रेषितवान्। एवं भिन्नभिन्नसन्दर्भे अन्यानि उदाहरणानि वयं वक्तुं पारयामः। सम्यक् यदि नियमः अवगम्यते छात्राः, तदा सहजतया कः कृदन्तः इति स्पष्टं भवति। नो चेत् नियमस्य यदि अवगमनं न अभवत् तदा कः कृदन्तः इति वक्तुं न शक्यते। पश्यतु, भूतकृदन्तः तवतु प्रत्ययः। अग्रे गच्छामः। अत्र किं प्रवृत्तं पश्यतु, भरतनाट्यं। किं प्रवृत्तं प्रियछात्राः? भरतनाट्यं। पश्यतु, महिलाः नृत्यं कृतवत्यः। महिलाः किं कृतवत्यः? नृत्यं कृतवत्यः। भरतमुनेः नाट्यशास्त्रम् अतीव प्रसिद्धं, सर्वत्र प्रख्यातमस्ति। सर्वे भरतनाट्यस्य अभ्यासं कुर्वन्ति खलु। कथं सुन्दरं नृत्यं! महिलाः नृत्यं कृतवत्यः। कृतवती कृतवत्यौ कृतवत्यः। एवमेव पठितवती पठितवत्यौ पठितवत्यः। माता कथाम् उक्तवती। गुरवः अथवा शिक्षिकाः कथाम् उक्तवत्यः, पठितवत्यः, दत्तवत्यः। एवं बहुवचनरूपं। बह्व्यः महिलाः सन्ति खलु, अतः कृतवत्यः इति व्यवहारः। समीचीनं। विध्यर्थककृदन्तः। पश्यन्तु, तव्यत् प्रत्ययः अनियर् प्रत्ययः। यदि तव्यत् प्रत्ययस्य नियमम् अवलोकयामः, विद्यर्थे सकर्मकधातोः कर्मणि अकर्मकधातोः भावे च भवतः। यदि धाविति धातुः भवति भावे प्रयोगः, यदि पठिति धातुः भवति सकर्मकः कर्मणि प्रयोगः। एवं विद्यर्थे सकर्मकधातोः कर्मणि अकर्मकधातोः भावे च भवतः। अर्थः ज्ञातः? समीचीनम्। उदाहरणं पश्यामः। बालकेन पाठः पठितव्यः। पठितव्यः अवश्यं करणीयम् इत्यर्थः। यदा गुरुः आदिशति छात्रान् उद्दिश्य अवश्यं करणीयं, भवता पठितव्यः इति कथयति। एवमेव बालकेन पाठः पठनीयः। तव्यत् प्रत्ययः यदा भवति पठितव्यः, अनिर् प्रत्ययः यदा भवति पठनीयः। एवमेव कर्तव्यः करणीयः, लिखितव्यः लेखनीयः, द्रष्टव्यः दर्शनीयः। एवं अन्यानि उदाहरणानि अवलोकयामः। समीचीनं। सन्दर्भानुगुणं वाक्यस्य प्रयोगं कर्तुं प्रयत्नः विधेयः, प्रयत्नं कुर्मः। सहजतया वाक्यरचनाभ्यासः भविष्यति, आत्मविश्वासः वर्धते। दातव्यं दानीयं, पठितव्यं पठनीयम्। अत्र पठितव्यः विध्यर्थककृदन्तः, तव्यत् प्रत्ययः अस्ति, अतः एषः विध्यर्थककृदन्तः। अनिर् प्रत्ययः विध्यर्थककृदन्तः। अत्र किं प्रचलति पश्यन्तु, दृश्यं पश्यन्तु। बालिकाभिः व्यायामः करणीयः। बालिकाभिः व्यायामः करणीयः। यदि सदृढं शरीरम् आवश्यकं, शरीरमाद्यं खलु धर्मसाधनम्, आरोग्यमेव भाग्यमिति वदामः। यदि शरीरं सदृढं भवति, मानसिकसामर्थ्यं वर्धते, चिन्तनशक्तिः वर्धते, सर्वं वयं सहजतया पठितुं शक्नुमः, उत्साहः वर्धते। सोत्साहानां नास्त्यसाध्यं नराणाम् इति कथ्यते। अतः प्रतिदिनं योगाभ्यासः करणीयः। तदा एषः व्यवहारः बालिकाभिः व्यायामः करणीयः। विध्यर्थककृदन्तः। करणीयः अनियर् प्रत्ययः, विध्यर्थककृदन्तः। ज्ञातं खलु। अग्रे गच्छामः। अधिगतपाठ्यांशाः कृदन्तः, कृदन्तभेदाः, कृदन्तव्ययानि, तत्र भेदाः, कृदन्तनामपदानि, तत्र भेदाः, उदाहरणानि। सर्वान् विचारान् ज्ञातवन्तः। पश्यन्तु,
क्रियाकलापः पाठितस्य विषयस्य आधारेण क्रियाकलापः प्रदत्तः प्रथमं विजातीयपदं लिखत समूहेतरपदं लिखत लिखिता पठित्वा उक्तं प्रविष्टः गत्वा प्रविश्य विलिख्य रामाय पठनीयः द्रष्टुं निपीय पीत्वा छात्राः सहजतया जानन्ति पश्यतु पठित्वा इति उत्तरम् एवं रामाय इति उत्तरं पठनीयः इति उत्तरं समीचीनम् अग्रे गच्छामः सूक्तोत्तरं चित्वा लिखत इति अस्ति समीचीनं गम् त्वा गत्वा पठित्वा किं भवति पश्यामः पश्यतु पठित्वा इति योग्यम् उत्तरम् अग्रे गच्छामः अपरः प्रश्नः गतवान् अत्र एषः कृत्प्रत्ययः भवति भवन्तः जानन्ति पश्यतु डी न ए अपि न बी अपि न तर्हि उत्तरं किं क्तवतु इति उत्तरं समीचीनं क्तवतु गतवान् भूतकृदन्तः अग्रिमः प्रश्नः तव्यत् अनियर् प्रत्ययौ अस्मिन् अर्थे भवतः पश्यतु विध्यर्थककृदन्तः इति यदा पाठितः तदा एते विचाराः परिशीलिताः पश्यन्तु विद्यर्थे भवतः किम् उत्तरं विद्यर्थे एतौ प्रत्ययौ भवतः समीचीनम् अस्मिन् वृत्ते प्रदत्तस्य धातोः बहिर्दत्तप्रत्ययान् संयोज्य रूपाणि लिखत इति अस्ति उदाहरणार्थं पठ् धातुः दत्तः पठति इति भवति खलु एवमेव शत्रुप्रत्ययस्य संयोगेन पठन् पठित्वा खलु एवमेव पठितुं पठितव्यं पठनीयः पठितवान् पठितः एवं तत्र रूपाणि सिद्ध्यन्ति प्रियछात्राः एवमेव गम् धातोः लिख् धातोः दा धातोः सर्वेषां धातूनां प्रत्ययस्य संयोगः यदा क्रियते किम् उदाहरणं सिद्ध्यति इति गृहे उपविश्य सम्यक् कार्यं कुर्वन्तु अध्ययनं कुर्वन्तु समीचीनम् इदानीं गृहकार्यं किञ्चिदिव पश्यामः उत्तराणि लिखत इति अस्ति समीचीनं कृदन्तं नाम किं वर्तमानकालार्थे परस्मैपदिना धातोः कः प्रत्ययः भवति भूतकालार्थे धातोः कौ प्रत्ययौ भवतः एवम् अग्रे अपि अन्यः प्रधानप्रश्नः प्रदत्तः कृपया लिखन्तु प्रियछात्राः कृदन्तनामपदानि चित्वा प्रत्ययस्य नाम लिखत कृदन्तपदानि चित्वा समीचीनम् एवमस्ति अग्रे चतुर्थपदं लिखत इति अन्यः प्रधानः प्रश्नः तत्र उत्तराणि एवं सन्ति समीचीनम् एवं वयम् अद्य कृदन्तविषये कृदन्तव्ययं कृदन्तनामपदम् इत्यादि विचारान् अवलोकितवन्तः प्रियछात्राः गृहे उपविश्य एतेषां विषये इतोपि अधिकरूपेण ज्ञातुं प्रयत्नं कुर्वन्तु अन्यान्यसंस्कृतगुरवः आगत्य पाठयन्तः सन्ति सर्वेषां तत्र अध्यापनं बोधनं सम्यक् प्रचलति इत्युक्त्वा पुनः पुनः गृहे उपविश्य पुनर्मननं कुर्वन्तु व्याकरणं विना भाषायाः विकासः न भवति ज्ञानस्य विकासः न भवति अतः सहजतया व्याकरणस्य अध्ययनम् अनिवार्यं सम्यक् पठन्तु शुभं भूयात् धन्यवादः।